धूपस्वा दीपस्वा धूपदीपार्थे आचमनं सदा अदोहो नैवेद्य संस्कार वीक्षणं प्रोक्षणश्चैव ताडनम् अवगुण्ठनं धेनुमुद्राङ् महामुद्रयायं परिकरणानि सरस्वती दिव्ये सोहो नैवेद्यं स्वाहा नैवेद्यार्थयमृतप्रणवसे स्वाहा। ॐ प्राणाय स्वाहा पानाय स्वाहा व्यानाय स्वाहा दानाय स्वाहा समानाय स्वाहा। ॐ स्वाहा हस्ते पुष्पदं गृहीत्वा सरस्वती देवी मनस्मितकरां जाश्वेतपद्मान्दितां श्यामा पातु सरस्वतीर्भगवतीं निःशेषजाड्याम्बहां सरस्वती महाभागे विद्ये कमललोचने विश्वरूपि विशालाक्षि विद्यादेहि नमोऽस्तु ते। स्थलमातृकाभ्योऽत्र जलमातृकेभ्यो नमः। जलमातृकामायामि जलमातृकाभ्योऽत्र यः गच्छ यदिष्टात्राधिष्ठानं गृह्णीतम् आवाहनं संस्थापनं सन्निधानं सन्निरोधन सकलीकरणम् अवगुण्ठनं धेनुमुद्रां मृत्कृत्य महामुद्रायं परिमातृकेभ्यो स्थलमातृकेभ्यो।